श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उत्तरकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे तत्र सर्वादौ अस्माभिः सूत्रं पठितं घञ्च भावकरणयोः इति। नाम घञ् प्रत्यये परतः तत्र भावकरणयोः अर्थे गम्यमाने रञ्जेर्नलोपः भवतीति सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र रञ्जे रागः इति रूपं साधितम् अकर्तृचकारके संज्ञायाम् इत्यनेन तत्र प्रत्ययः विहितः करणे भावे अपि भवति, भावे इत्यनेन अतः साधितं। तत्र अनयोः किं रज्यति अस्मिन्निति रङ्गः अत्र अधिकरणार्थः वर्तते इति कृत्वा अत्र न लोपः न जातः। अपि च प्रकृते संज्ञायाम् इति प्रायिकं वर्तते, घञ्च नैव अकर्तृचकारके संज्ञायाम् इत्यत्र को भवता लाभो लब्धः इति असंज्ञात्वेपि घञ् दृश्यते इति कृत्वा ततः उक्तम् इतः उत्तरं भावे अकर्तरिकारके इति कृत्यलुटो इति यावत् द्वयम् अपि अनुवर्तते इति। ततः स्यदोजवे इति अग्रिमं सूत्रं पठितं स्यन्देः घञ् न लोपो वृद्ध्यभावश्च निपात्यते इत्युक्तम्। स्यदो वेगः अन्यत्र स्यन्दः इति पठितं। ततः अवौदैतौद्मप्रश्रथैमश्रथाः इति सूत्रं पठितम्। अवौद इत्यादयः शब्दाः अत्र निपात्यन्ते। अवौदः अवक्लेदनम्, एध इन्धनम्, इन्धनम्, ओद्म उन्दनं, शन्थेर्नलोपो वृद्ध्यभावश्च प्रश्रथः हिमश्रथः इति उदाहरणद्वयं दृष्टं। ततः परिमाणाख्यायां सर्वेभ्यः इति अग्रिमं सूत्रं पठितं। तत्र परिमाणाख्यायां गम्यमानायां ततः सर्वेभ्यः धातुभ्यः अकर्तरिचकारके घञ् प्रत्ययः भवति इति अर्थः दृष्टः। आजपोर्बाधनार्थमिदमिति तत्र उक्तं। तण्डुलनिचायः एकः तण्डुलनिचायः, तण्डुलानां निचायः राशिः परिचिद्यते इति, नाम तण्डुलनिचायः इति उदाहरणं साधितं। ततः द्वौ शूर्पनिष्पावौ, शूर्पेण निष्पावौ, निष्पाव इति शब्दः अत्र साधितः घञन्तः। ततः द्वौ कारौ इति उदाहरणान्तरं साधितम्। अत्र विक्षिप्यमाणः धान्यादिः परिचिद्यते कारौ इत्यत्र। तदनन्तरं वार्तिकं पठितं दारजारौ कर्तरिणिलुक् च इति। तत्र दृविदारणे दृ वयोहानौ आभ्यां ण्यन्ताभ्यां कर्तरिघञ् निलोपं बाधित्वा णिलुक् च इत्यर्थः इति अर्थः वार्तिकस्य दृष्टः। दारयन्ति इति दाराः, जरयति इति जारः, उपपतिः इति अर्थे जारः इति अपि रूपं तत्र साधितं। ततश्च इङश्च इति अग्रिमं सूत्रं पठितं। तत्र इङ् इति धातोः अकर्तरिचकारके भावे च घञ् प्रत्ययः भवति इति अर्थः दृष्टः। अचोपवादः इति तत्र उक्तम्। उपेत्य अस्मात् अधीयते उपाध्यायः
इति रूपं साधितं। ततः वार्तिकं पठितम्। अपादाने स्त्रियाम् उपसङ्ख्यानं तदन्ताच्च वागीश् इति अग्रिमं तत्र उदाहरणं पठितं। क्षन्तव्यः, वार्तिकम् इदं पठितं। तत्र उपाध्याय उपाध्यायी इति रूपद्वयं दृष्टं। विकल्पेन ङीष् अत्र भवति। घञ् अपि विहितः एतेन वार्तिकेन अपादाने अर्थे स्त्रियां। तदनन्तरं वार्तिकं पठितं श्रुवायुवर्णनिवृतेषु इति। घञ् विधायकमेव, नाम श्रु इत्येतस्मात् घञ् वायुवादिषु अर्थेषु भवति इति। शारः इति एव रूपं सर्वत्र अर्थः भिद्यते। शारो वायुः, कर्णे घञ्, शारः वर्णः, चित्रीकरणमिह धात्वर्थः, निव्रियते आव्रियते अनेन इति निवृतम् आवर्णं, बाहुलगात् कर्णे क्तः। तृतीयार्थे इदम् उक्तं, निवृत्तशब्दस्य अर्थः उक्तः। उदाहरणं तु तत्रापि शार इत्येव। गौः इव आकृतनीशारः इति उदाहरणं वस्तुतः। नीशार प्रायेण शिशिरे कृशः आकृतप्रावरण इत्यर्थः इति तत्र अर्थः उक्तः। ततः अक्षार्थे अपि अयं शारशब्दः भवति। तदर्थं तत्र भाष्यस्य प्रयोगः उदाहृत्य दर्शितः ग्रन्थकारेण। प्रसव्यगामिनां शाराणाम् इति वार्तिककारप्रयोगात् अक्षेष्वपि शार इति भवति इति तत्र उक्तम्। अक्षेषु अपि शारशब्दः, नाम अक्षार्थे अपि शारशब्दः प्रयुज्यते इति तत्र पठितम्। एतावन्ति सूत्राणि गते पाठे पठितानि। गतपाठस्य अन्ते व्याख्यापङ्क्तयः इत्थमासन्। अपादान इति पुरस्तादपवादन्यायेन इङश्चेत्यस्या च एव अपवादत्वात् स्त्रियान्तुक्तिं स्यादिति तद्बाधनायायम् आरम्भः। घञनुक्रमम् अजपोर्विषय इति वचनात् स्त्रियां घञ् स्यात् इति स्त्रियां ग्रहणम् उपाध्यायेति। क्षन्तव्य अहं तु तत्त्वबोधिनीं पठितुम् आरब्धवान्, तथा नास्ति। बालमनोरमायाः अन्तिमः पङ्क्तिः पठामि। अविभक्तिक इति लुप्तपञ्चमीक इत्यर्थः। वायुवर्णे निवृते च कर्तरि श्रु धातोर्घञित्यर्थः। अबोपवादः शारो वायुरिति शीर्यन्ते पर्णफलादीनि यैरिति विग्रहः। तदाह कर्णे घञिति चित्रीकरणमिति शीर्यन्ते चित्रीक्रियन्ते पटादयः अनेनिति भावः। गौरिवेति भाष्यस्थं श्लोकार्धं नीशार इति उपसर्गस्य घञ् इति दीर्घः। अक्षेशारशब्दं साधयति प्रदक्षिणेति वार्तिककारप्रयोगादिति पञ्चमस्य द्वितीये अनुपदसर्वान्नायानयम् इति सूत्रे स्थितमिदं किं वार्तिकम् इति भावः। इति एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे तत्र चतुर्थः पाठः उणादिप्रकरणस्यास्य प्रवृत्तः अभूत्। एवञ्च तत्र सद्यः वयं घञप्रपञ्चनं पठन्तः स्मः। तत्र पूर्वम् उणादिचर्चा काचित् जाता, ततः परं वस्तुतः वयं घञप्रपञ्चने एव स्मः अधुना। नाम प्रकरणे अपि कः विचारः प्रचलति, कश्च विचारः एतावत्पर्यन्तं कृतः वर्तते इति एतेषां विषयाणां यदि स्पष्टता भवति तर्हि इतोपि प्रकरणस्य बोधः सरलतया सुगमतया स्पष्टतया च भवति। भवतु नाम अग्रे मूले व्याख्यायां च सूत्रं पश्यामः। उपसर्गे रुवः इत्यस्ति। उपसर्गे इति सप्तम्यन्तं भवति, रुवः इति पञ्चम्यन्तं भवति।
एवं खलु तत्र रु इति धातोः पञ्चम्यन्तम् अत्र पदं प्रयुक्तं वर्तते। ततः तत्र प्रकृते पदरुजविषस्पृशो घञ् इत्यतः घञ् इत्यनुवर्तते। धातोः प्रत्ययः परश्चैते अधिकारः अकर्तरिचकारके भावे इत्येतद्द्वयञ्च अनुवर्तते। तत्र उक्तमेव खलु, नाम मूले एव उक्तं खलु, नाम कृत्यलुटो बहुलम् इति यावद्द्वयमपि अनुवर्तते इति। अपि च कृत्यलुटो बहुलम् इति तु 13,000 सूत्रं भवति। अतः बहूनि सूत्राणि तन्मध्ये वर्तन्ते। अस्तु, नाम घञः अकर्तरिचकारके अपि च भावे इत्यनयोः विस्तृतं प्रपञ्चनम् इतोपि अग्रे पठनीयम् अस्ति इति भावः। अस्तु, तर्हि मूले तु शेषपूर्णेन सूत्रार्थः उक्तः घञ् तावदेव। व्याख्याता कथयति घञ् इति शेषः, सूत्रार्थमपि कथयति उपसर्गे उपपदे रुधातोर्घञित्यर्थः अबपवादः इति। उदन्तलक्षणः अप् रुदोरप् इत्यनेन प्राप्तः भवति, तस्यायमपवादो भवति इति भावः। समीचीनं। तर्हि सं रु घञ् वृद्धिः अचोञ्यणिति सं रौ आवादेशः सन् मकारस्य अनुसारः भवति। सं राव् संराव विभक्तिकार्ये कृते संरावः इति सिद्ध्यति। सम्यक् प्रत्युदाहरति मूले किम् उपसर्गे किं रवः। सम्यक्। तत्र तु ऋदोरप् इत्यनेन अबेव, एवं खलु। यदि उपसर्गः तत्र नास्ति, अकर्तरिचकारके भावेव। एवमेव अन्ये अपि उपसर्गाः यदि प्रयुज्येरन् तर्हि अत्र घञ् इति प्रत्ययस्य प्रवृत्तिः द्रष्टुं शक्या। तत्र संरावः इत्येतस्य अर्थः तत्र शब्दः इति कोशे दृश्यते। अस्तु, एवम् अग्रिमं सूत्रम् अधुना वयं पश्यामः। व्याख्याता अग्रिमं सूत्रं यद् मूले वर्तते तत् त्यक्तवान् अस्ति। वयं तत् पश्यामः। यतः तत् आष्टमिकं सूत्रं भवति। यद्यपि तथा नास्ति, परन्तु अविशेषात् त्यक्तवान् स्यात्। अस्तु, वयं तु पठामः। तत्र मूले दृश्यते सूत्रम् अभिनिसस्तनःशब्दसंज्ञायाम् इति। तत्र अभिनिसः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। स्तनः इत्यपि पञ्चम्यन्तं भवति। शब्दसंज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तं भवति। स्तनः आद्यं पदद्वयं तु तत्र पञ्चमी विभक्तेः एकवचने एव भवति। ततः प्रकृते पदान्तस्य मूर्धन्येणकोः इति अधिकारः तत्र अष्टमाध्याये अनुवर्तते। सहे साडस्सः इत्यतः सः इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। अस्मात् कस्मात् अभिनिस् इति समुदायात्। तत्र समाहारः वर्तते, यद्यपि अभिश्च निश्च शब्दस्य संज्ञा शब्दसंज्ञा तस्यां शब्दसंज्ञायाम्। अस्तु, परन्तु तत्र समुदायः अपेक्षितः। अस्मात् स्तनः सस्य मूर्धन्यः, एवं खलु। अभिनिष्टानो वर्णः इत्यस्ति, एवं खलु। तर्हि तत्र अभि नि
अभि निस् अस्मात् परतः तत्र धातुः प्रयुज्यते स्तन् इति, एवं खलु। तस्य तस्मात् घञ् इति प्रत्ययः भवति, एवं खलु। भावे इति घञ् प्रत्ययः द्रष्टुं शक्यते, अथवा अकर्तरिचकारके संज्ञायाम् इति वा द्रष्टुं शक्यते। उपधः वृद्धिः भवति, एवं खलु। किमासीत्? अभिनिस् अभिनिसः इत्युक्तं खलु, यतः अभि अपि च निस् इति उभयम् अपेक्षितम्। अभिनिस् स्थान एवं खलु। तर्हि अभिनिस्स्थान इत्यवस्थायां तत्र अभिनिस् इत्यतः परतः विद्यमानस्य स्तनधातोः सकारस्य षत्वं भवति। अभिनिस् ष, ततः ष्टुत्वेन तकारस्य, धातोः तकारस्य टकारः अभिनिस्ष्टान अभिनिस्ष्टान सम्यक्। अधुना अत्र उपसर्गस्य यः सकारः वर्तते तस्य सकारस्य रुत्वं तदनन्तरं विसर्गः भवेत् इति अहं चिन्तयामि। अतः मूले अभिनिष्टानः वर्णः इति एकशकारयुक्तमेव रूपं, नाम निस् इत्येतस्य सकारः क्व गतः तन्न दृश्यते। अतः क्वचित् पाठः अत्र काशिकादिषु शकारद्वययुक्तः अपि दृश्यते। नाम षत्वानन्तरम् अस्य सकारस्यापि पुनः ष्टुत्वेन षकारः एव लभ्यते। अतः अभिनिष्टानः वर्णः, विकल्पेन लोपव्यवस्था तु द्रष्टव्या। लोपः प्रायः अत्र नावगम्यमानः वर्तते। अतः प्रकृते द्विषकारयुक्तं रूपं भवेत् इति मम भाति। काशिकायां क्वचित् एवं द्विषकारयुक्तं रूपं पश्यन्नस्मि, तद् युज्येत इति चिन्तयामि। अस्तु, तर्हि अत्र यदि लोपव्यवस्थां न पश्यन्ति तर्हि अवश्यं शकारद्वयमेव अवगच्छन्तु इति अहम् अत्र भवतां कृते सूचयामि। भवतु नाम संज्ञायां किम् अभिनिस्तनि अत्र सम्यक् अस्ति। अत्र विसर्गस्य नाम निस् इति उपसर्गस्य तत्र विसर्गत्वेन श्रवणं जायमानं वर्तते। अभिनिस्तनि अत्र उपसर्गद्वयमपि अस्ति, परन्तु शब्दसंज्ञा अत्र गम्यमाना नास्ति। अभिनिस्तनति मृदङ्गः अत्र इति। मृदङ्गशब्दः यः वर्तते सः तत्र कस्यचित् शब्दविशेषस्य संज्ञा नास्ति। अभिनिष्टानः इति तु कस्यचित् अक्षरस्य सामान्यतया अक्षरस्य कृते अपि उच्यते, नाम शब्दस्य कृते अपि उच्यते। विसर्गस्यापि क्वचित् इदं नाम श्रूयते कोशादिषु, विसर्गस्य पर्यायत्वेनापि इदं श्रूयते इति भावः। सम्यक् इति कश्चन विशेषः, नाम षत्वव्यवस्था घञ् सम्बद्धा षत्वव्यवस्था एषा वर्तते। यद्यपि तत्र मूले नाम एतद् षत्वविधायके सूत्रे घञः चर्चा नास्ति, परन्तु घञ् सति अत्र कश्चन संज्ञाशब्दः निर्मितः भवति इति कृत्वा सम्बन्धः वर्तते इति कृत्वा इदं सूत्रम् अत्र आनीय उपन्यस्तं ग्रन्थकारेण। अस्तु, इदानीं वयम् अग्रिमं सूत्रं
पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। समियुद्धृदुवः इति। तत्र समी इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। युद्धृदुवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र यु दृ दु येषां समाहारः भवति। प्रकृते अकर्तरिकारकसंज्ञायाम् इत्यतः अकर्तरिकारके भावे इति सूत्रात् भावे इति च अनुवर्तते। पादारूजविषस्पृशो घञ् इत्यतः घञ् इति च अनुवर्तते। अतः तत्र सूत्रार्थः अस्माभिः अधुना द्रष्टव्यः। तत्र कथयति व्याख्याता समित्युपसर्गे उपपदे यु दृ दु एभ्यः घञित्यर्थः अबपवादः। अपः नाम उदन्तलक्षणस्य अपः अयम् अपवादो भवति। सम्यक्। तर्हि तत्र संयूयते मिश्रीक्रियते गुडादिभिः इति संज्ञावः नाम खाद्यविशेषः। एवं खलु पश्यामः कोशकारः किं कथयति। संज्ञावः घृतक्षीरादिपक्वगोधूमः एवम् एवं। गोधूमशब्दसिद्धिश्च अस्माभिः गुधधातोः मप्रत्यये परतः तत्र दीर्घः अपि भवति इति सर्वम् उणादिषु पठितम्। अस्तु। पिष्टकविशेषः इत्यपि तत्र कथयति। सम्यक्। तदनन्तरं किं न स्पष्टमुक्तम् अत्र अस्माकं ग्रन्थकारेणापि मूले संयूयते मिश्रीयते गुडादिभिरिति संज्ञा नाम युमिश्रणामिश्रणयोः समुपसर्गपूर्वकात् युमिश्रणामिश्रणयोः इति धातोः घञ् प्रत्ययः वृद्धिः आवादेशः संज्ञाव असंज्ञावः गुडादिभिः संज्ञावः पिष्टविकारोपूपविशेषः नाम अपूपविशेषः भवति इति भावः। ततः सन्द्रावः इत्युच्यते। अत्र दृ इति धातुः भवति। दृ इति गत्यर्थकः भवति। किम् एतदर्थं विशेषेण कोशे किमपि उक्तं वा इति पश्यामः। सन्द्रावः पलायनम् इत्यमरः इति कल्पद्रुमे उच्यते। दु धातुः वर्तते अग्रे एवं खलु। टुदु उपतापे इति धातुः भवति। पूर्वं तु दृ धातुः सन्द्राव इत्यत्र सः तु गत्यर्थकः भवति इति। तर्हि सं दु घञ् सर्वापि प्रक्रिया पूर्वदेव। अपि च तत्र समः मकारस्य उपसर्गत्वात् पुनः तत्र एतत् परसवर्णत्वात् नकारः एव लभ्यते। सन्दावः इत्येतस्य कृते अपि पलायनम् इत्येव उच्यमानं वर्तते कोशेषु। अस्तु। पलायनम् इत्यर्थः भवतु नाम। अग्रे सूत्रं पश्यामः। व्याख्याता इङ्गितं करोति अग्रिमसूत्रं प्रति। षिणी मूलं पश्यामश्चेत् षिणी भुवोनुपसर्गे इति अस्ति मूले। तत्र षिणीभुवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। अनुपसर्गे इति सप्तमी विभक्तेः एकवचनान्तं भवति। श्री णी भू येषामत्र समाहारद्वन्द्वः भवति। न उपसर्गः अनुपसर्गः तस्मिन् अनुपसर्गे अकर्तरिकारके भावे अपि च घञ् इति एते अनुवर्तन्ते। सूत्रार्थः अवलोक्यताम्। उपसर्गे असति अनुपसर्गे इत्यतः अयमर्थः लब्धः।
श्री नी भू एभ्यः घञ् इत्यर्थः। अणि अर्थात् अणीयप्रापणे णोनः इति भवति। अजपोरपवादः इति एरज्वा अथवा सतिनिमित्तेषु एरच् अपि च किं तद् ऋदोरप् इत्येतस्य वा अयमपवादो भवति इति भावः। तर्हि श्री घञ् वृद्धिः भवति, श्रायः इति रूपं साध्यते। नाम वृद्धेः अनन्तरम् अचुण्यणिति वृद्धेः अनन्तरम् आयादेशः भवति एचोयवायावः इत्यनेन इति सिद्ध्यति। श्रयणम् अथवा आश्रयः इति अर्थः भवति। नीधातोः घञ् तत्रापि एवमेव वृद्ध्यादिकं भवति। नायः इति सिद्ध्यति। नयः अथवा नीतिः इति तस्य अर्थः भवति। भावः भूधातोः भावः इति सिद्ध्यति। अस्मिन् विषये नाम यद्यपि पूर्वमपि अस्माभिः प्रकारान्तरेण भावशब्दः साधितः, परन्तु अनुपसर्गे सति विशेषः एषः उच्यमानः वर्तते। कथयति अनुपसर्गे किं प्रश्रयः तत्र एरच् इत्यनेन अजेव एवं खलु। प्रणयः अत्रापि प्रभवः प्रभवः इत्यत्र अप् एवं खलु। तत्र प्राणायाः इत्यत्र तु एरच् अपि च प्रश्रयः इत्यत्रापि एरच् इत्यनेन अच् प्रत्ययः। प्रभवः इत्यत्र तु उकारान्तः इति कृत्वा ऋदोरप् इत्यनेन अप् भवति। सर्वत्र गुणः यथा यथम् अयादेशः अवादेशश्च ज्ञातव्यः। अग्रे कथयति कथं प्रभावो राज्ञः इति प्रयोगः दृश्यते खलु। तत्र उपसर्गः अस्ति। तर्हि प्र उपसर्गपूर्वकात् भूधातोः कथं घञ् प्रयुज्यते? अजेव खलु वक्तव्यः, प्रभवः इत्येव खलु वक्तव्यं न वा? तर्हि तत्र कथयति बाहुलकादिति मूले आदौ मूले पश्यामः। कथं प्रभावो राज्ञः इति प्रकृष्टो भावः इति प्रादिसमासः। ओह तथा वा? नाम प्रादिसमासः उच्यते। नाम भावशब्दः पृथक् साध्यते, तदनन्तरं प्रादिसमासः क्रियते। प्रपूर्वकात् भूधातोः घञ् प्रसङ्गः अयं नास्ति। अतः एवं प्रकारान्तरेणापि सिद्ध्यन्ति शब्दाः इति भावः। अस्तु, अग्रे पुनः कथं राज्ञो नयः इति बाहुलकात्। तर्हि नयः इत्यत्र अनुपसर्गत्वम् अस्ति, उपसर्गः प्रकृते नास्ति उपपदभूतः। तर्हि नायः इति घञन्तत्वेनैव खलु साधनीयं। बाहुलकात् तदेव कृत्यलुडो बहुलम् इति बहुलग्रहणादित्यर्थः। कृत्यलुडो बहुलम् इत्यत्र च सिद्धान्तः पूर्वं कृत एव अस्ति। कृतो बहुलम् इति वक्तव्यम् इति भावः। तर्हि कृतप्रत्ययाः अपि बहुलं प्रवृत्तिं भजन्ते यथा उणादयः बहुलं प्रवृत्तिं भजन्ते इति। यद्यपि एषः विषयः नास्माकम् अभिनवः, पूर्वम् असकृत् श्रुतः वर्तते। सम्यक् इति अत्रत्यः कश्चन विशेषो भवति। अग्रे सूत्रं पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते। वौक्षुष्वः इत्यस्ति। तत्र वौ इति सप्तम्यन्तं भवति, क्षुश्रुवः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तदेव अकर्तरिचकारके संज्ञायाम् इत्यतः अकर्तरिकारके भावे इति सूत्रं पदरुजविषस्पृशो घञ् इत्यतः च घञ् इति अनुवर्तते। सूत्रार्थः व्याख्यात्रा उच्यते। अपि च क्षुश्रुवः इति खलु उक्तं। तर्हि तत्र क्षु अपि च श्रु अनयोः समाहारद्वन्द्वः भवति। सम्यक् तदेव कथयति व्याख्यातौ अर्थं। वि इत्युपसर्गे उपपदे क्षु श्रु धात्वोः
घञ्त्यर्थः अबपवादः नाम ऋदोरपि इत्यनेन प्राप्तः यः अप् तस्यायमपवादः इति भावः। एवं खलु। तर्हि तत्र टुक्षु शब्दार्थकः धातुः भवति, श्रु इति तु श्रवणार्थकः भवति, पूर्वं सुष्ठु पठितः वर्तते इति वयं जानीमः। वि उपसर्गपूर्वकात् क्षु धातोः घञ् वृद्धिः भवति, आवादेशः भवति इति सर्वं वयं जानीमः। विक्षावः इति रूपं सिद्धं भवति। शब्दः इति अमरकोशे अस्य अर्थः उच्यते। कासः इत्यपि अर्थः तत्र दृश्यते कोशेषु। तदनन्तरं विश्रावः इति चापि तत्र रूपं दृश्यते। किमपि नास्ति, विपसर्गपूर्वात् श्रुधातोः घञ् भवति, वृद्ध्यादिकं भवति। विशेषेण श्रावः नाम अतिप्रसिद्धिः इति अर्थे विश्राव इति शब्दः प्रयुज्यते कोशेषु अथवा वाङ्मये। वौ किं क्षवः श्रवः तथा चेत् अप् एव भवति ऋदोरप् इत्यनेन इति भावः। तत्र अपि सति तु वृद्धिर्न जायते, गुणः भवति, अवादेशः भवति इत्येतावानेव व्यत्यासः। सम्यक्। अग्रिमं सूत्रं पश्यामः। व्याख्याता मूले व्याख्यायां च सूत्रं दृश्यते। अवोदोर्नियः इति। तत्र अवोदः नैव, कथं पदच्छेदः, अवोदोः इति सप्तमी विभक्तेः द्विवचनान्तं भवति। नियः इति पञ्चम्यन्तं भवति। अवश्च उद् च अवोदौ तयोः अवोदोः इति। अकर्तरिकारके भावे पदरुजविषस्पृशो घञ् तथा घञ् प्रत्ययः परश्च धातोः प्रत्ययः परश्च एते च अधिकाराः यथावत् सन्ति। अग्रे व्याख्याता सूत्रार्थं कथयति। अव उत अनयोः उपपदयोः नी धातोर्घञित्यर्थः। अजपवादः इति नाम एरच् इत्यनेन प्राप्तः अच् एतेन बाध्यते इति। तर्हि तत्र अवनायः अधोनयनम्, अधः भागं प्रति नयनम् अवनायः इत्युच्यते। तर्हि अव उपसर्गपूर्वात् नी धातोः घञ् भवति, वृद्धिः आयादेशश्च अवनायः। उन्नायः ऊर्ध्वनयनम्। तर्हि उद उपसर्गपूर्वकात् नी धातोः घञ् सति वृद्धिः भवति। तत्र यरोनुनासिकनुनासिको इति दकारस्य नत्वं भवति। उन्नाय उन्नाय विभक्तिकार्ये कृते उन्नायः इति च सिद्ध्यति। सम्यक्। अग्रे कथयति। मूले कथम् उन्नयः उत्प्रेक्षा इति बाहुलकात्। नाम उन्नयार्थे तत्र उत्प्रेक्षार्थे उन्नय इति शब्दः अपि श्रूयते खलु। अतः तस्य रूपसिद्धिः कथम् इति बाहुलकात् प्रकृते घञ् न भवति। तत्र एरचित्यनेन अजेव भवति इति भावः। व्याख्याता कथयति उन्नय इत्यस्य विवरणम् उत्प्रेक्षेति। उत्प्रेक्षा अलङ्कारादिषु नाम अलङ्कारशास्त्रे प्रयुज्यते। अतः सः अस्य अर्थः भवति नाम अथवा सा उत्प्रेक्षा इति अर्थः उन्नयशब्दस्य भवति इति भावः। तत्र उत्प्रेक्षा इत्येतस्य अर्थं यदि पश्यामः तर्हि तु नाम पारिभाषिकः अर्थः तु शास्त्रेषु एव द्रष्टव्यः। अनवधानम् इति भवति। काव्यालङ्कारविशेषः भवति। अनवधानार्थम् अनवधानमिति अर्थः उत्प्रेक्षा इत्येतस्य
भवति। उत्प्रेक्षते इति उत्प्रेक्षा। सम्भावनम् अथोत्प्रेक्षा प्रकृतस्य समेन यत् इति अस्य अर्थः। एवं कोशादिषु विस्तरेण दृश्यते। अस्तु, ततः इदानीं वयम् अग्रिमं सूत्रं पश्यामः। व्याख्यात्रा अग्रिमं सूत्रं त्यक्तं दृश्यते, वयं पठामः। मूले अस्ति प्रेदृस्तुस्रुवः इति। प्रे इति सप्तम्यन्तं भवति, दृस्तुस्रुवः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र अकर्तरिचकारके संज्ञायाम् इत्यतः अकर्तरिकारकेत्यनुवर्तते, भावेत्यनुवर्तते, धातोः प्रत्ययः परश्च एते च अनुवर्तन्ते। पदरुजविषस्पृशो घञ् इत्यतः घञ् इति च अनुवर्तते। यथा पूर्वमेव अनुवृत्तयः वर्तन्ते। सूत्रस्य अर्थः भवति प्र इति उपपदे सति दृ स्तु सृ एभ्यः धातुभ्यः घञ् इति प्रत्ययः भवति। दृ धातुः गत्यर्थकः वर्तते, स्तु अर्थात् ष्टुञ् स्तुत्यर्थकः वर्तते, सृ धातुरपि गत्यर्थकः वर्तते। सम्यक्। अतः प्रद्रावः इति दृधातुमादाय रूपम् अत्र भवति। अस्यापि पलायनम् इत्यर्थः दृश्यते कोशे, इतोपि द्रष्टव्यं विस्तरार्थम् अन्येपि अर्थाः भवेयुः वा इति। ततः प्रस्तावः इति प्रसिद्धः वर्तते, अवसरः इत्यपि तस्य अर्थः वर्तते, प्रसङ्गस्तुतिः इत्यपि उच्यते। ततः सृ इति अस्ति खलु, तत्र प्रस्रावः इति च भवति। मूत्रं, मूत्रादिषु अर्थेषु प्रस्रावशब्दः प्रयुज्यते। अस्तु, ततः मूले उक्तं प्रे इति किं, द्रवः, स्तवः, स्रवः। प्र इति नास्ति चेत् तदा तु अवेव भवति इति भावः। तर्हि स्राव इति न, पार्थक्येन द्राव, स्ताव, स्राव इत्यादयः प्रयोगाः प्रायः न युज्यन्ते इत्येव एतावता अवगम्यते। परन्तु तत्र स्वातन्त्र्येणापि स्रावः इति दृश्यते, प्रयोगः श्रूयते। तथा चेत् बाहुलकाद्व्यवस्था काचित् द्रष्टव्या भवेत्। समीचीनं भवतु। अग्रे सूत्रं वर्तते, तत्प्रति व्याख्याता इङ्गितं करोति। निरभ्योः, मूले पश्यामश्चेत् निरभ्योः पूल्वोः इत्यस्ति। तत्र निरच अभिश्च निरभी तयोः निरभ्योः इति सप्तमी विभक्तेः द्विवचनान्तम् इदं पदम् अवगन्तव्यम्। एवं खलु। पूल्वोः, पूश्च लूश्च पूल्वौ तयोः, पूल्वोः षष्ठी अस्ति, परन्तु पञ्चम्यर्थे षष्ठी एषा अवगन्तव्या। सम्यक्। सर्वेपि अधिकाराः पूर्वदेव सन्ति। अकर्तरिकारके भावे पदरुजविषस्पृशो घञ् इत्यतः घञ्, अन्ये च धात्वादयः अधिकारः। अस्तु, तर्हि व्याख्याता सूत्रार्थं कथयन्नस्ति। निर अभि अनयोः उपपदयोः घञित्यर्थः अबपवादः निष्पूयते। मूले कथयति निष्पूयते शूर्पादिभिः इति निष्वापो धान्यविशेषः, क्षन्तव्यं निष्पावो धान्यविशेषः इति। निष्पाव इति उदाहरणम् अस्माभिः वार्तिके अपि पूर्वं पठितं। तर्हि अत्र निष्पूर्वकात् पूधातोः घञ् भवति। धातोः उपसर्गस्य सत्त्वस्य ऋत्वं विसर्गत्वं ततः षत्वं भवति। निष्पावः धान्यविशेषः इत्युच्यते। एवमेव तत्र
अभिलावः इति च अग्रे उच्यमानं वर्तते उदाहरणम्। छेदनं लूयछेदने इति भवति खलु, अतः छेदनम् इत्यादयः अर्थाः दृश्यन्ते कोशेषु, इति अर्थः दृश्यते कोशेषु। तर्हि निर्पूर्वकतया निष्वापः इति दृष्टम्, अभिपूर्वकतया अभिलावः इति च उदाहरणं दृष्टं। दलकृत्यं कथयति निरभ्योः किं पवः लवः, तथा तत्र चेत् उदन्तलक्षणः तत्र अवेव प्रवर्तते ऋदोरपि इत्यनेन इति भावः। सम्यक्। अग्रिमं सूत्रं वर्तते मूले व्याख्यायाञ्च उन्योर्ग्रः। तत्र उन्योः इति सप्तमी विभक्तेः द्विवचनान्तं भवति, ग्रहः इति पञ्चम्यन्तं भवति। ग्रह उत च निश्च उन्नी तयोः उन्योः अकर्तृकारके संज्ञायाम् इत्यतः अकर्तृकारके भावे पदरुजविषस्पृशो घञि इत्यतः घञि इति च अनुवर्तते। व्याख्याता सूत्रार्थं कथयति उत् नि इत्युपपदयोः घञ् इत्यर्थः अबपवादः इत्युच्यते। तर्हि तत्र एवं ग्रह नाम कस्य पञ्चम्यन्तं गृनिकरणे इति धातोः इदं पञ्चम्यन्तं भवति। सम्यक्। तर्हि घञि परतः वृद्धिः जायते, गार उद्गार इति भवति। उद्वमनम् इति अर्थः, शब्दः इत्यपि अर्थः भवति, कण्ठगर्जनम् इत्यपि भवति। अतः विभिन्नाः अर्थाः दृश्यन्ते अत्रापि कोशेषु। ततः नि इति पूर्वकात् निगार इति भवति। निगारः नाम निगरणम् अथवा भक्षणम् इत्यपि अर्थः दृश्यते कोशेषु। उन्योः किं गरः, तथा चेत् तत्र ऋदन्तलक्षणः अवेव प्रवर्तते, अपि सति तु गुणः एव भवति। अतः तत्र गरः इत्येव भवति इति भावः। इति एतत् सूत्रगतः विशेषः भवति। अग्रिमं सूत्रम् अधुना वयं पश्यामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते कृधान्ये इति। कृ इति लुप्तपञ्चमीकं पदं भवति, तदेव कथयति व्याख्याता कृ इति लुप्तपञ्चमीकं तदाह कृ इत्यस्मात्, एवं खलु। अपि च अकर्तरिचकारके संज्ञायामित्यतः कर्तरिकारके भावे प्रत्ययः परश्च पदरुजविषस्पृशो घञि इत्यतः घञि इति च यथावत् पूर्वत् अनुवर्तते अत्रापि, यथा पूर्वम् अत्रापि अनुवर्तते। मूले सूत्रार्थः उक्तः खलु, कृ इत्यस्मात् धान्यविषयकात् उन्योर्घञि स्यात्। आम् आम् आम्, तत्र उन्योर्ग्रः इत्यतः उन्योः इत्यस्यापि अनुवर्तनं वर्तते। धान्ये विषये गम्यमाने। तर्हि यद्यपि धातुः अत्र कृ विक्षेपे इति भवति, विक्षेपार्थक एव अत्रापि ग्राह्यः, परन्तु धान्येन तत्र विषयसम्बन्धः भवेत् इति भावः। तत्र उत्कारो धान्यस्य विकारो धान्यस्य, उदुपूर्वकात् उत्कारः, विपूर्वकात् विकारः, क्षन्तव्यं निपूर्वकात् निकारः, उत्कारः निकारः, वि इति नास्ति, क्षन्तव्यः, नि इत्येव, यतः अनयोरेव अनुवृत्तिः अत्र अस्ति। निकारो धान्यस्य, कोऽर्थः विक्षेपः इत्यर्थः, एवं खलु। नाम क्वचित् क्षेपणं स्वीकृत्य क्वचित् संस्थापनं, परकं क्षेपणम् इति भावः। धान्ये किं भिक्षोत्करः, पुष्पनिकरः, अत्र चेत् ऋदन्तलक्षणः अजेव भवति, क्षन्तव्य अवेव भवति, ऋदोरप् इत्यनेन सूत्रेण इति भावः। तर्हि भिक्षायाः उत्करः, भिक्षोत्करः उत्कर इति भवति। पुष्पाणां निकरः,
तत्र निकर इति शब्दः, पुष्पनिकर इत्यत्र नाम समासः अस्ति, तत्र निकर इति शब्दः च तत्र सिद्ध्यति इति भावः। निकरः प्रायः समूहार्थे प्रयुज्यते। एवमेव उत्करः इति शब्दः स्तूपविशेषार्थे प्रयुज्यते। अन्यः अपि अर्थः भवितुमर्हति। अग्रे सूत्रं वर्तते मूले व्याख्यायाञ्च यज्ञे समिस्तुवः इति। तत्र यज्ञे इति सप्तम्यन्तं भवति, समी इति अपि सप्तम्यन्तं भवति, स्तुवः इति तु तत्र पञ्चम्यन्तं भवति। अनुवृत्तयः पूर्वदेव अकर्तरिकारके भावे पदरुजुविषस्पृशो घञ् इत्यतः घञ् धात्वादयः च अधिकाराः अनुवर्तन्ते। व्याख्याता सूत्रार्थं कथयति। समित्युपपदे स्तु धातोः घञ् स्यात्, यज्ञविषये प्रयोगः इत्यर्थः। यज्ञविषये गम्यमाने इति भावः, यज्ञविषये प्रयोगे इत्यर्थः। एवं खलु कथयति। अधिकरणे ल्युटोपवादः, अधिकरणे यः ल्युट् विधीयते तस्यायमपवादः भवति इति। संस्तव इत्यस्य विवरणम् अस्तु, आदौ मूले पश्यामः। समेत्य स्तुवन्ति यस्मिन् देशे छन्दोगाः सः देशः संस्तावः इति। समेत्य नाम सम्भूय, स्तुवन्ति स्तुतिं कुर्वन्ति यस्मिन् देशे छन्दोगाः, छन्दसां ये गायनं कुर्वन्ति, सः देशः संस्तावः देशः इत्युच्यते। तर्हि अत्र यज्ञविषयः गम्यमानः वर्तते। छन्दसां एतादृशस्तवः, एतादृशसंस्तावः यज्ञे भवति, अतः अयं देशः संस्तावः देशः वर्तते। अधिकरणे अत्र घञ् वर्तते इति विशेषः। यज्ञे किं संस्तवः परिचयः इति। अत्र यज्ञार्थः नास्ति, तर्हि अत्र कोऽर्थः परिचयः इति अर्थः वर्तते। संस्तवः, तदेव व्याख्याता कथयति। संस्तवः इत्यस्य विवरणं परिचय इति, तावदेव इति विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं पश्यामः। अधुना मूले व्याख्यायाञ्च सूत्रं दृश्यते। प्रेस्त्रो यज्ञे इति। तत्र प्रे इति सप्तम्यन्तं भवति, स्त्रः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र स्त्रुञ इति धातोः निर्देशः अत्र कृतः वर्तते, स्त्रः इति। अयज्ञे इति सप्तम्यन्तं भवति। तत्र तदेव पूर्वदेव अनुवृत्तयः भवन्ति प्रकृते अपि, अकर्तृचकारके भावे घञ् धात्वादयश्च, पदरुजुविषस्पृशो घञ् इत्यतः घञ्। अस्तु, मूले कथयति अयज्ञे इति छेदः। अत्र स्त्रः यज्ञे, स्त्रो यज्ञे इति नावगच्छन्तु। स्त्रः अयज्ञे इति अत्र विग्रहः अवगन्तव्यः। प्रकृतत्वादिति व्याख्याता कथयति। मूले पश्यामः। यज्ञे इति प्रकृतत्वात् कथयति। यज्ञे इति तु छेदो न सम्भवति, पूर्वसूत्रात् यज्ञग्रहणाद्यनुवृत्त्यैव सिद्धेरित्यर्थः। तथा छेदः किमर्थं कर्तव्यः? गतसूत्र यज्ञे इत्येव अर्थः यदि अपेक्षितः, तर्हि गतसूत्रादेव यज्ञ इत्येतस्य अनुवर्तनं सम्भवति खलु। एवं खलु इति भावः। तर्हि तत्र उच्यते, उदाहरणम् उच्यते।
व्याख्याता कथयति प्र इत्युपपदे स्तधातोर्घञित्यर्थः। तत्र ऋवर्णः लुप्तः वर्तते। स्तृ न दीर्घः ऋवर्णः तत्र भवति। स्तृ इति धातोः भवति घञ् इति भावः। स्तृञ आच्छादने इति धातुः पूर्वं पठितः। प्रस्तारः इति भवति। एवं खलु कथयति इष्टकासन्निवेशविशेषः इति याज्ञिकाः नाम प्रस्तारशब्दस्य एवम् अर्थं ते कथयन्ति इति भावः। इष्टिकासन्निवेशविशेषः एवं खलु नाम इष्टकाभिः निर्मितः कश्चन स्थलविशेषः। अस्तु तत्र कथयति अयज्ञे किं बर्हिषः प्रस्तरः मुष्टिविशेषः। बर्हिषः प्रस्तरः तत्र घञ् न भवति अबेव भवति इति भावः। तस्य अर्थः कः? मुष्टिविशेषः। बर्हिषः नाम कुशानां मुष्टिविशेषः नाम मुष्टिपरिमिते भागे यावन्ति बर्हिंषि समायान्ति सः प्रस्तरः इत्युच्यते इति भावः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रम् अधुना पश्यामः। सूत्रं भवति प्रथने वावशब्दे इति। तत्र प्रथने इति सप्तम्यन्तं भवति। अपि च अग्रिमं पदं भवति वौ। द्वितीयं पदं वौ इति भवति। तृतीयं पदम् अशब्दे इति भवति। न शब्दः अशब्दः तस्मिन् अशब्दे सप्तमी तत्पुरुषः ज्ञेयः। कर्तरिकारके भावे पदरुजविषस्पृशो घञ् इत्यतः घञ् इति च अनुवर्तते। प्रेस्त्रो यज्ञे इत्यतः स्त्रः इत्यपि अनुवर्तते। तत्र व्याख्याता कथयति वौ शब्दे इति छेदः तदाह विपूर्वादिति मूलसूत्रार्थः उक्तः यः वर्तते तं पश्यामः। विपूर्वात् स्तृणातेः तदेव स्तृण्याच्छादने इति भावः। घञ् स्यात् अशब्दविषये प्रथने इति। एवं खलु अशब्दविषये प्रथनं नाम विस्तारः। अशब्दविषयकः विषयकं प्रथनं यदि विवक्षितं भवति तदा इति भावः। तर्हि तत्र पटस्य विस्तारः इत्युच्यते। तर्हि अत्र शब्दस्य विस्तारः नास्ति, पटस्य विस्तारः वर्तते। पटः नाम वस्त्रं, तस्य विस्तारः। तर्हि उपसर्गपूर्वकात् स्त्रीधातोः घञ् वृद्ध्यादिकं भवति, विस्तार इति रूपं सिद्धं भवति। दलकृत्यं कथयति प्रथने किं तृणविस्तरः। अत्र प्रथनत्वं नास्ति। प्रथनं नाम तद् विस्तृतत्वम् इत्येव अर्थः। एवं खलु अतः प्रथनत्वविवक्षा नास्ति इति कृत्वा घञ् अपि न भवति, अबेव भवति तृणविस्तरः। अशब्दे किं ग्रन्थविस्तरः। एवं खलु अत्र ग्रन्थः नाम ग्रन्थे शब्दानां विस्तारः खलु भवति। एवं शब्दानां खलु प्रथनं भवति। अतः प्रकृते विस्तरः नाम अबेव भवति इति भावः। ग्रन्थविस्तरः। तर्हि विस्तारः विस्तरः इत्यनयोः प्रयोगे एवं रीत्या अवगन्तव्यं। वदन्ति खलु शास्त्रकारः इत्यन्यत्र विस्तरः नाम अन्यत्र प्रथनम् अन्यत्र विस्तृतत्वेन उक्तं वर्तते इति भावः। सम्यक् इति प्रथने वावशब्दे इत्यत्र कश्चन विशेषः अस्ति। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च दृश्यते सूत्रं छन्दो नाम्नि च। अष्टाध्याय्यां सूत्रद्वयमिदं वर्तते। युगपदपि अत्र इदं सूत्रम् उच्यमानं वर्तते। आदौ
प्रकृतं सूत्रं तार्तीकं सूत्रमादौ पठामः तृतीयाध्यायस्थं। तत्र छन्दो नाम्नि इति सप्तम्यन्तं भवति, च इति अव्ययपदं भवति। छन्दसः नाम छन्दो नाम तस्मिन् छन्दो नाम्नि इति षष्ठी समासः च अत्र भवति। अकर्तरिचकारके संज्ञायाम् इत्यतः अकर्तरिकारके भावे पदरुजुविषौ स्पृशो घञि इत्यतः च घञि इत्यनुवर्तते। स्त्रो यज्ञ इत्यतः स्त्रः इति च अनुवर्तते। सम्यक् तदेव कथयति स्त्र इत्यनुवर्तते। नाम स्त्रूण्य आच्छादनित धातोः अत्रापि सम्बन्धः वर्तते इति भावः। सम्यक्। ततः व्याख्याता कथयति विपूर्वात् स्त्रुधातोः प्रथने वावशब्दे इत्यतः वौ इत्यपि अनुवर्तते, तदपि न विस्मर्तव्यम्। अस्तु, अतः एव अयमर्थः लभ्यते खलु। विपूर्वात् स्त्रूयधातोः घञ् स्यात् अक्षर इयत्तात्मकच्छन्दसः संज्ञायाम् इति भावः। शब्दविषयत्वात् पूर्वेण अप्राप्ते वचनम् इदं भवति इति भावः। सम्यक्। तर्हि तत्र किं जातं? वि स्त्रू घञ् वि तद् वृद्धिः भवति। विस्तार घञ् विष्ठारः पङ्क्तिश्छन्दः। पङ्क्तिः इत्याख्यं छन्दः विष्ठार इत्युच्यते, परन्तु एतावता षत्वं न सिद्धं वर्तते अस्माकं वा न वा। अतः तत्र षत्वविषये अग्रे व्यवस्था द्रक्ष्यते। ततः पूर्वं मूले कथयति, व्याख्याता इङ्गितं करोति। कर्मधारय इति मूले पश्यामः। विस्तीर्यन्ते अस्मिन् अक्षराणि इति अधिकरणे घञ्, छन्दो नाम्नि चेत्यनेन विहितः घञ् अधिकरणे वर्तते। ततः कर्मधारयः नाम वि अपि च स्तार अनयोः कर्मधारयः वर्तते इति भावः। तत्र वा अथवा विष्टारपङ्क्तिः इत्यत्र विष्ठारपङ्क्तिः इत्यत्र कर्मधारयः कथयति। विष्ठरश्चासु विष्ठारश्चासु इति वक्तव्यं। वस्तुतः विष्ठार ठकारः नायाति खलु, टकारः अस्ति सः। विष्टारश्चासु इति वक्तव्यं। विष्टारश्चासु पङ्क्तिश्चेति विग्रह इति भावः, नाम कर्मधारय समासः भवति इति भावः। सम्यक्। षत्वविषये तु इतोपि पठनीयं वर्तते। नाम विष्टारपङ्क्तिः इति पदे कर्मधारय वर्तते। अत्र तु साधितं रूपं विष्टार इत्येव वर्तते इति भावः। अतः ठकार इव यद् मूले दृश्यमानं वर्तते तत् परिष्करणीयं। सः न ठकारः, सः टकारः इत्येव। अस्तु, इदानीम् अग्रिमसूत्रस्य योजनां कुर्वन् कथयति व्याख्याता। ननु सात्पदाद्योः इति निषेधात्, सात्पदाद्यो इति शब्दस्य निषेधः वर्तते खलु। आदेशसकाराभावाच्च धातौ विद्यमानः यः सकारः वर्तते सः आदेशसकारभूतोऽपि नास्ति। कथमिह षत्वम् इत्यतः, नाम षत्वम् अत्र कथं वा वक्तुं शक्यते इत्यतः छन्दो नाम्नि इति, नाम आष्टमिकं सूत्रं पश्यामः। छन्दो नाम्नि च इत्यस्ति। सम्यक्। तर्हि अत्र तदेव छन्दसः नाम छन्दो नाम तस्मिन् छन्दो नाम्नि सप्तमी विभक्तेः वचने च इति अव्ययपदं भवति। ततः तत्र व्याख्याता कथयति वृक्षासनयोर्विष्टरः इत्युत्तरं सूत्रं, तदनन्तरम् इदं सूत्रं वर्तते। अतः तत्र विष्टरः इत्येतस्य अनुवृत्तिः आयाति इति अवगन्तव्यं। कथयति वेदप्रसिद्धसंज्ञायां विष्टरशब्दः निपात्यते इत्यर्थः। परन्तु विष्टर इति शब्दः निपात्यते तत् सत्यं वा न वा? तत्र षत्वव्यवस्था यथा
विष्टर् इति शब्दे वर्तते, तद् विष्टार् इति शब्दे अपि अवगन्तव्या इति अवगन्तव्यं। मूले सूत्रार्थं पश्यन्तु। विपूर्वकात् स्तृणातेर्घञन्तस्य सस्य षत्वं स्याच्छन्दो नाम्नि इति षत्वम्। परन्तु वृक्षासनयोर्विष्टरः इति अस्तु, विष्टरः इति अनुवर्तते, परन्तु विष्टर् इति प्रयोगः नास्ति, अत्र विष्टार् इति प्रयोगः अस्ति इति स्मर्तव्यम्। एवं खलु। छन्दो नाम च विष्टारपङ्क्तिः इति गम्यते, न तु विष्टर् इत्यनेन गम्यते इति भावः। अतः षत्वं भवति, षत्वानन्तरं विष् स्तार ष्टुत्वं भवति। तकारस्य टकार विष्टार इति च सिद्ध्यति। सम्यक्। इति एतावान् विशेषः अत्र वर्तते। अग्रिमं सूत्रमादाय वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं श्रौत्रार्हन्ति जणैर्गुणैर्महर्षिभिरहरदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उत्तरकृदन्तप्रकरणस्यास्य अस्माकं क्रमे एषः पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।